कदाचित् गोपालान् विहितं मघसंभार विभवान् निरीक्ष्यत्वं शौरे मघवदमुद्वंसितु मनाः विजानन्नप्येतान् विनय मृदु नन्दादि पशुपान् अपृच्छत् को वयं जनक भवताम् उद्यमयिति बभाषे नन्दस्त्वां सुतननुविधेयो भगवतो मको वर्षे वर्षे सुखयति स वर्षेण पृथिवी नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीवाहि पशवः इति श्रुत्वा वाचं पितुरयि भवानाह सरसं धिगेतन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचिता महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते इदं तावत् सत्यं यदिह पशवो नः कुलधनं तदा जीव्यायासौ बलिरचल भर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवाक्षितितले ततस्तेऽप्याराध्या इति जगदितत्वं निजजनान्दे भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमददुरुक्चैः क्षितिभृते व्यधुप्रादक्षिण्यं सुभृशमनमन्नादरयुताः त्वमादश्चैलात्मा बलिमखिलमाभीर पुरतः अवोचश्चैवं तान् किमिह विदथं मे निगदितं गिरीन्द्रोऽनन्वेष स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ता जगृषुरखिलो गोकुलजुषः परिप्रीता याता खलु भवदुपेता व्रजजुषो व्रजं यावत् तावन् निजमखविभङ्गं निशमयन् भवन्तं जानन्नप्यधिकरजसा क्रान्तहृदयो न सेहे देवेन्द्रस्त्वदुपरचितात् मोन्नतिरपि मनुष्यत्वं यातो मधुभिदपि देवेष्वविनयं विदत्ते चेन्नष्ट त्रिदश सदसां कोऽपि महिमा तदश्चत्वं शिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिल मघव दुर्मदनिधिः त्वदा वासं हन्तुं प्रलयजलदानम्बुरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयमप्रेभगमनः प्रतस्तेऽन्यैरन्तर्दहन मरुदात्यैर्विकसितो भवन्मायानैव त्रिभुवनपते मोहयति कम् सुरेन्द्रकृद्धश्चेत्
द्विजकरुणया शैलकृपयापि अनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपाने अहो किन्नायातो गिरिभिधिति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन् मम गदान्।